सक्षणम् अभिरासं जुहोतना यस्य भाग्निरश्वयो यस्य केतवः यस्येवा विश्वा भुवनानि सर्वाः सर्वत्तिकाभिरभिसंवसारः जाताय वै नमो नमः भवे भवे राज भवे भव स्वमा भवोद्भवाय नमः ेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तरुद्रलोमेभ्यः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ब्रह्माधिपतिर्ब्रह्मणाधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ॐ कर्पूरगौरम् करुणावतारम् संसारसारम् भुजगेन्द्रहारम् सदासङ्गम् हृदयारण्ये भयं भवानी सहितं नमामि पुण्डरीकाक्ष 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 पुनातु